उन्मग्ने झटिति तदा धराधरेन्द्रे। उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितय गणेऽपि सर्पराजे। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। वैवश्यं परिशमयन् अविवृधस्तान्। Now let us repeat again. उन्मग्ने झटिति तदा धराधरेन्द्रे। उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितय गणेऽपि सर्पराजे। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। वैवश्यं परिशमयन् अविवृधस्तान्। Now we will sing two lines together, okay? उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। Now let us repeat two lines together again. उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। Now let us sing the full sloka slowly. उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन् अविवृधस्तान्। Now let us repeat the full sloka slowly. उन्मग्ने झटिति तदा धराधरेन्द्रे। निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितय गणेऽपि सर्पराजे। वैवश्यं परिशमयन्। अविवृधस्तान्। Now let us learn how to sing in the Parayanams. This version will be little bit faster, okay? उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेथुर्दृढमिह सम्मदेन सर्वे। आविश्य द्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन् अविवृधस्तान्। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। कृष्णा गुरुवायूरप्पा चरणम्।